ओम श्री गुरुभ्यो नमः। अग्रिमकार्यक्रमः देवनिश्चितं नाम्ना एका लघुनाटिका। एषा विशेषा कथा अस्माकं गुरुदेवेन श्री पद्मनाभन कृष्णदासवर्येण दत्ता च रचिता। एषा दिव्या कथा जगति अन्यत्र कुत्रापि न लभ्यते। गुरुदेवस्य सदृशात् विभूतिपुरुषात् एतां कथां प्राप्य वयं धन्याः स्मः। इदानीं पश्यामः देवनिश्चितम्। अगला कार्यक्रम है देवनिश्चितम। इसे हमारे पूज्य गुरुदेव पद्मनाभन कृष्णदासवर्य ने रचाया है। यह जो कथा है हमें कहीं और नहीं मिलेगी संसार में। और अब देखते हैं हम देवनिश्चितम। हम बड़े सौभाग्यशाली हैं, यह कथा हमें प्राप्त हुई है। चलिए देखते हैं। नमो नमः महोदय। मां स्मरति वा? कथं मिलितवन्तौ ज्ञातं किम्? अहं स्मरामि। अहं प्रतिदिनं रेलस्थानके प्रातः 10 वादनतः 12 वादनपर्यन्तम् उपविष्टवान् आसम्। तत्र मिलितवन्तौ ननु? पूर्वं तु भवान् तत्र प्रतिदिनं दृष्टः, परन्तु सम्प्रति यदा पूर्वं भवान् तत्र न दृश्यते, अतः बहुजनान् पृष्ट्वा भवतः पत्रसङ्केतं प्राप्य वयं भवन्तं द्रष्टुम् आगच्छामः। तस्मिन् समये स्थानकप्रवेशकं कृत्वा अहं रेलस्थानके नागपुरतः आगतेन रेलयानेन मम पुत्र्याः आगमनम् अपेक्षन् प्रतीक्षां कृतवान्। वस्तुतः आवां प्रतिदिनं रेलयानेन लोनावालानगरं गतवन्तौ आस्म। रेलस्थानके भवन्तं प्रतिदिनं दृष्टवन्तौ। भवान् तु सर्वदा खिन्नः अपि च नितरां रोदनं कुर्वन् तत्र उपाविशत्। भवतः दुःखं मनसि खेदं जनयति स्म। एकदा अहं भवन्तं पृष्टवान् अपि किमर्थम् एतावत् रोदनम् इति। स्मरति किल? आम्, स्मरामि। मम रोदनस्य कारणमासीत् किञ्चित्। मम केवलम् एका पुत्री, तया विना मम जीवने कोऽपि नास्ति। किञ्चित् कालात् पूर्वं मम भार्या दिवङ्गता। एकः गृहपः आसीत्। सः एव नित्यकार्याणि अपि च मम संरक्षणम् अकरोत्। मम पुत्री नागपुरनगरे निवसत्। तस्याः तत्र वासम् अहं न ऐच्छत्। अहम् एकाकी आसम्, अतः मया सह निवसतु इति अहं ताम् उक्तवान्। परन्तु नागपुरनगरे उद्योगे तस्याः महती प्रीतिः, अतः तत्रैव निवासं कर्तुम् ऐच्छत् सा। एकदा मां द्रष्टुम् आगमिष्यति इति सा माम् उक्तवती। अतः एवं रेलस्थानकं गत्वा तत्र नागपुरतः आगतेन रेलयानेन तस्याः आगमनस्य प्रतीक्षां कुर्वन् उपविष्टवान् आसम्। सा न आगतवती, अतः एव अहं रुदितवान्। आम्, अहं स्मरामि। बहवः जनाः माम् अपृच्छन् केन कारणेन रोदिति इति। ते चिन्तयन्ति स्म यदहं केनापि मानसिकरोगेण पीडितः आसम्। परन्तु तथा तु न आसीत् किमपि। अहं तु बहु साधारणः भक्तिमान् च पुरुषः अस्मि। मम जीवने अहं कानपि पीडां च क्षतिं च न कारितवान्। मम नित्यपूजायां भगवान् श्रीकृष्णः प्रत्यक्षः भूत्वा अवदत् यदहं प्रतिदिनं यदि रेलस्थानकं गत्वा तत्र तस्य नागपुरतः आगतस्य
रेलयानस्य प्रतीक्षां कुर्वन् मम पुत्र्याः कृते यदि रोदनं करिष्यामि तर्हि अवश्यं तां प्राप्स्यामि इति। भगवान् श्रीकृष्णः, अहो आश्चर्यम्। अन्य एकः प्रसङ्गः स्मर्यते। एकदा यात्रापत्र सङ्ग्रहीतुं रेलस्थानक आरक्षकम् आहूय उक्तवान्, एषः वृद्धः पुरुषः नित्यं विमर्दस्य कारणम्, अपि च प्रतिदिनं तस्य रोदनेन महती बाधा सञ्जायते इति। रेलस्थानक आरक्षकः आगत्य उक्तवान्, यत् भवान् तु कस्यापि अपायं न कृतवान्, अतः कापि कार्यवाही न आवश्यकी। आम्, अहमपि स्मरामि। आरक्षकस्य निर्णयः समीचीनः आसीत्। अस्तु, अहम् इदानीं किञ्चित् विश्रामाय अन्तः गच्छामि। भवन्तः सर्वे सौख्येन तिष्ठन्तु, निश्चयेन भोजनं च स्वीकुर्वन्तु। सावधानेन गच्छतु, भवान् श्रान्तः दृश्यते। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण। अस्तु। भगवान् श्रीकृष्ण, तस्य पुत्री किं जातम्? अहं वदामि वास्तविके किम् अभवत्। अहं रेलस्थानकस्थिते हिकिन्बोथम्स् पुस्तकालये कर्मचारिणी आसम्। आम्, अहं जानामि। अहं भवतीं तत्र बहुवारं दृष्टवान्। अहमपि तत्र स्थानके एव चायं विक्रीणामि खलु? आम्, प्रतिदिनम् एषः वृद्धः पुरुषः रेलस्थानके उपविश्य रोदनं कुर्वन् दृष्टः मया। सः तस्य पुत्र्याः प्रतीक्षां कृतवान्, किन्तु सा न आगतवती, अतः नितरां रोदितवान्। तस्य कृते किमपि करणीयमेव इति अतीव इच्छा मम। बहवः जनाः मां तस्य विषये पृष्टवन्तः। भवान् अपि मां तस्मिन् विषये एव पृष्टवान्, स्मरति वा? आम्, स्मरामि। सः किमर्थं नित्यं रोदिति इति अहं भवतीं पृष्टवान्। नित्यं मम मनसि सः एव प्रश्नः, सा एव चिन्ता। सः प्रतिदिनं तस्य पुत्र्याः कृते रेलस्थानके प्रतीक्षां कुर्वन् आसीत्। रेलयाने तस्य अनुपस्थितया सः नितरां दुःखेन रुदितवान्। तस्य अवस्थां दृष्ट्वा अहं तस्मै एकं चषकं चायमपि दत्तवान्। तर्हि तेन रेलयानेन तस्य पुत्री आगतवती किम्? वस्तुतः तस्य नागपुरतः आगच्छन्ती पुत्री कारयानेन प्रवासं कृतवती। तस्य यानस्य चिरात् दुर्घटनया तस्याः मृत्युः अभवत्। सः तु एतस्याः वार्तायाः श्रवणेन मानसिकाघातं प्राप्य मूर्छितवान्। हे भगवन्, एवं? सः 20 दिनेभ्यः पर्यन्तं तस्याम् अवस्थायां रुग्णालये आसीत्। तत्समये तस्य बान्धवाः तस्य पुत्र्याः अन्तिमसंस्कारं कृतवन्तः। हा हन्त, कीदृशं दुर्दैवम्। तर्हि अनन्तरं तत्सर्वं सः कथं स्वीकृतवान्? वस्तुतः तस्मात् मानसिकाघातात् सः किमपि न स्मरति। किमपि न स्मरति? तस्य पुत्र्याः मृत्योः विषये अपि न स्मरति? न, सः किमपि न स्मरति। अत्र ममापि काचित् कथा।
मम बाल्यकाले एव मम मातापितरौ दिवङ्गतौ। तदनन्तरं मम मातुलः एव मां पालितवान्। केभ्यश्चित् दिनेभ्यः पूर्वं मम मातुलः अपि दिवङ्गतः। तदनन्तरम् एतस्मिन् जगति मम अन्यः कोऽपि न आसीत्। अहं बहुवारं भगवान् श्रीकृष्णस्य वाणीं श्रुतवती, एतं वृद्धं पुरुषं पितारूपेण स्वीकरोतु इति। भगवद्वाणी तदा किं कृतवती भवती? तदा भगवतः आज्ञां स्वीकृत्य एकस्मिन् दिने अहं तं वृद्धम् उक्तवती, पितः अहं प्रत्यागच्छामि इति। एतत् श्रुत्वा सः अत्यानन्दितः अभवत्। तस्य अश्रूणि न स्थगितानि एव। तदा अहं तम् उक्तवती, इदानीम् अहम् आगच्छामि, कृपया रोदनं मा करोतु, इतः परं सर्वं कुशलं भवेत् इति। तदा सः अश्रूणि आमृच्य आनन्देन माम् आलिङ्गितवान्। आवां गृहम् आगतवन्तौ। एतत् सर्वम् अहं मम पितुः पुरतः न वक्तुं शक्नोमि। सः तु विमुखः खिन्नः च जायते, अपि च पुनः रोदनं करिष्यति। सः एव मम पिता, अपि च अहं तस्य पुत्री। आवां परस्परं बहु सन्तुष्टौ स्मः। अद्भुतम् अहो भगवतलीला। एकः गोपः आसीत् किल, तस्य किम् अभवत् तर्हि? मम आगमनेन तस्य सेवायाः आवश्यकता न आसीत्, अतः सः निर्गतवान्। अस्तु, इदानीं भगवतः कृपया सर्वं हि सम्यक् जातं खलु? सत्यमेव। अति उत्तमम्, अति उत्तमम्। महोदय, अहं भवन्तं पूर्वं कदापि न दृष्टवान्। अहं हैदराबाद् नगरं गच्छन् आसम्। तदा रेलस्थानके एतं वृद्धं पुरुषं नितरां रोदनं कुर्वन् दृष्टवान्। हैदराबाद् नगरं गमनानन्तरमपि तस्य वृद्धस्य किम् अभवत्? सः कथं तावत् रोदिति स्म? एते विचाराः मम मनसि सदैव सन्ति एव। अस्तु। तस्य क्षेमस्थितिं प्रति अहं चिन्तितः जातः। अतः तस्य क्षेमस्य विषयस्य अन्वेषणाय अहं प्रत्यागच्छामि। किन्तु इदानीम् एतत् सर्वं श्रुत्वा दृष्ट्वा च अहं बहु सन्तुष्टः अपि च तृप्तः च अस्मि। बहु तृप्तः अस्मि अहम्। अति उत्तमम्। हरे कृष्ण, हरे कृष्ण, हरे कृष्ण, हरे कृष्ण, हरे हरे कृष्ण, हरे कृष्ण। महोदय, इदानीं भवतः क्षेमं ज्ञात्वा वयं बहु सन्तोषम् अनुभवामः। धन्यवादः। भगवत्कृपया इदानीं मम पुत्री मया सह निवसति। मम जीवने तु सर्वं सुखम् इदानीं, कोऽपि क्लेशः नास्ति। हरे कृष्ण, हरे कृष्ण।